पूज्यानि शनैः च राज्यां रक्षपतिच्चां च रत्ननिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्योत्तरस्यां पथेश्वरि सौम्यानि यानि रूपाणि त्रैलोक्ये विचरान्ति देव यानि चात्यर्थघोराणि तैरक्षास्मांस्तथा भुवं खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसंगीतैरस्मान् रक्ष सर्वतः एवं ऋषिवाच एवं स्तः सुरैर्दिव्य पुष्पमय नंदनोद्भवै अर्चिता जगतां धातुधातुनानुलेपने भक्त्या समस्थितदशै दिव्य धूपैष्टधूपिता प्राप्रसाद सुमुखी समस्तान् प्रणतान् सुनान् देव्युवाच वीयतां प्रीतिसा सर्वे यदस्मत्तो विवाञ्छितं देवावचो भगवत्या कृतं सर्वं न किञ्चित् वसिष्यते यदयं यतः शत्रुरस्माकं महिषासुरः यदि चापि वरोदयस्त्वयास्माकं महेश्वरी तस्मिता संस्मिता त्वं नो हिंसेथा परमावृतः यश्चमत्यस्तैरुस्तां स्तोष्यतमरान्वितः तस्य वित्तदेववै धन्धारादि संपदां वृद्धे अस्मत्प्रसन्ना त्वं भवेथा सर्वदाम्बिके ऋषिर्वादी प्रसादिता देव जगतोऽर्थे ददात्मना दधे